త్రం లాగే గౌరీ నారాయణీ నభుస్తుతి मध्यमचरित्रं द्वितीयोऽध्यायः महिषासुरसैन्यवधः ध्यानम् ॐ अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं चर्म जलजं खण्डां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रवालप्रभां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिषेसुराणामथिते देवानां च पुरन्दरे सुरेर्महावीरे देवसैन्यं पराजितं जित्वा च सकलान् देवान् देवानिन्द्रोभून्महिषासुर ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेश गरुडध्वजौ यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राज्ञनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति सर्वे तेन भुवि विचरन्ति वी। यथा मर्त्या महिषेण दुरात्मना एतद्वक्कथितं सर्वं ममरारिविचेष्टितं शरणं च प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भृगुडीकुटिलाननौ ततोतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरत निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजस ज्वलन्दमिव ज्वलन्तमिव पर्वतम् ददृशुस्तेऽसुरास्तत्र ज्वाला व्याप्तदिगन्धरम् अतुलं तत्र तत्तेजस्सर्वदेवशरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं द्विषा यदभूच्छाम्भवं तेजस्तेनाजायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुरे विष्णुतेजसा सौम्येनस्तनयोर्युग्मं मैद्यं मध्यम् ऐन्द्रेण चाभवत् स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवद् वारुणेन च चा जङ्घोरु निदम्बस्तेजसा भुव ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यकौबेरेण च नासिका तस्यास्तु दन्दा सम्भूता प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्यमुदं प्रापु शूलं शूलाद्विनिष्कृष्य ददौ तस्यै नागधृक् चक्रं च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः <coughs> शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिभः ददौ तस्यै सहस्राक्षो घण्डामैरावदात् गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीन्दिवाकर कालश्च दत्तवान् खड्गं तस्याश्च तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा दिव्यं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्माददौ तस्यै परशुं चातिदर्मलम् अस्त्राण्यनेकरूपाणि तथोभेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरः स्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान्वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिप शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहा संमुहुर्मुहुः तस्यानादेन घोरेणा कृत्स्नमापूरितं नभ अमायतादिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकलालोकाः समुद्राश्च च कम्बिरे च चेलु सकलाश्च महीधराः जयेति देवाश्च मुदा तामूजुः तुष्टुगुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्तुरुदायुधाः आख्यमेतदिति क्रोधादाभाष्य अभ्यधावततं शब्दमशेषैरसुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयान् द्विषां पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां क्षोभिदाशेषपातालां धनुर्जा निःस्वनेनतां दिशो भुजसहस्रेण समन्दाद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्धरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतेषड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पश्चाषद्भिश्च नियुतैरसिरो मा असिलो महासुरः अयुतानां शतैषड्भिर्बाष्कळो युयुधेरणे गजवाजिसहस्रौघैरनेकैर्परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानां च पञ्चाशद्भिर्धायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुधशो रथनागहय गहयैर्वृताः युयुधुस्संयुगे देव्या सह तत्र सहतत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्दिनां तथा हयानां च वृतो युद्धे तत्रा भूर्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुस्संयुगे देव्याः खड्गैः परशुपट्टिषैः केचिच्चिक्षुभुश्शक्ति केचित्पाशांस्तथापरे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रुमु सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणि अनायतस्तानना अनायस्तानना देवी स्तूयमानासु मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोद्धुतसडो देव्यावाहनकेसरी चचारासुरसैन्येषु वनेषु हुदाशनः निःश्वासान्मुचेयांश्च युध्यमानारणेऽम्बिका तयेव सद्यः सम्भूता गणास् गनास, गणाशतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्दोऽसुरगणान् देवीशक्त्युपबृंहिताः अवादयन्दपटहान् गणाशङ्खांस्तथापरे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् खण्डास्वनविमोहितान् असुरान् भुविपाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथां परे तथा परे गदया भुवि शेरते वेमुश्च मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाशूलेन वक्षसि निराकृता शरौघेण केचिद्रनाजिरे सेनानुकारिणप्राणान्मुचुस्त्रितशार्दनाः केषाञ्चिद्बहवश्चिन्ना छिन्नग्रीवास्तधापरे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणा केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुद्धिताः कबन्धायुयुधुर्देव्या गृहीतपरमायुधाः ननुर्तुश्चापरे तत्र युद्धे तुर्यलया लयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तिष्टि पाणयः तिष्ठतिष्ठेति भाषन्दो देवी मन्ये महासुराः पातितैरथनागाश्वेरसुरैश्च वसुन्धरा अगम्यासाभवत्तत्र यत्राभूत्समहारणः शोणितौखामहानद्य सद्यस्तत्र प्रशुस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्ये क्षयं यथा वन्निस्तृणदारुमहाचयं स च सिंहो महानादमुत्सृजन्धुतकेसरः शरीरेभ्यो असूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुष्टुवुर्देवाः पुष्पवृष्टिमुचोदिवी सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिगे शरण्ये त्र्यम्बगे गौरी नारायणि नमोऽस्तु ते ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्दरे देवीमाहात्मे द्वितीयो अध्यायः ॐ श्री महादेव्यै नमः